ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो नमः मित्रं। मम नाम प्राञ्जलदीक्षितः। अद्य अहं पुनः एकं सूत्रं वर्तते स्थानिवदादेशो नलविधौ इति सूत्रम् अधिकृत्य किञ्चित् शेखरोक्तदिशा व्याख्यानं करोमि। तर्हि स्थानिवदादेशो नलविधौ अस्य सूत्रस्य यः निषेधांशः वर्तते इति सूत्रघटक यः निषेधवाक्यं वर्तते अनविधौ तस्य उपरि किञ्चित् व्याख्यानं करोमि। तर्हि प्राप्तौ सत्यां निषेधः इति धिया सूत्रघटकया वाक्यम् अस्ति स्थानिवदादेशः अस्य उपरि किञ्चित् विचारः प्रस्तूयते। तर्हि विधिवाक्ये पदद्वयं स्थानिवत् इति अव्ययसंज्ञकं प्रथमान्तं पदम् आदेशः इत्यपि प्रथमान्तं। स्थानिना तुल्यं स्थानिवत् इति विग्रहे तेन तुल्यं क्रिया चेत् भवति इति सूत्रेण स्थानिना यत् कार्यं लभते तत् कार्यम् आदेशोऽपि लभताम् इति लवनक्रियागततौल्यम् आदाय स्थानि इत्यत्र वति प्रत्ययः स्थानिवत् इत्यत्र वति प्रत्ययः। तथा च विधिवाक्यस्य अर्थः भवति आदेशः स्थानिवत् स्यात् अथवा आदेशः स्थानिवृत्ति धर्मान् भवति इत्यर्थो लभ्यते। इदानीं निषेधांशस्य उपरि विचारः प्रस्तूयते। तर्हि अलाविधिः अलविधिः इति षष्ठी समासे अलपदोत्तर षष्ठ्यर्थः सम्बन्धः स च सम्बन्धः स्ववृत्तिधर्मावच्छिन्न उद्देशताकत्वरूपः। अतः अल इत्यस्य विधिः इत्यनेन साकं स्ववृत्तिधर्मावच्छिन्न उद्देशताकत्वसम्बन्धेन अन्वयः। तथा च निषेधवाक्यस्य अर्थः भवति अलवृत्तिधर्मावच्छिन्न उद्देशताकविधौ आदेशो नास्थानिवत् इत्यर्थो लभ्यते। परन्तु अत्र प्रश्नः भवति अल इत्यनेन कस्य अलग्राह्यः स्थानिना आदेशस्य वा? यतोहि पाठक्रमे आदेशः प्रथमोपस्थितः वर्तते, सन्निकृष्टः प्रत्यासन्नः वर्तते, अतः आदेशस्यैव अलग्राह्यः। परन्तु एवं न वक्तुं शक्यते। कथम्? एकः नियमः अस्ति पाठक्रमात् अर्थक्रमो बलीयान् इति मीमांसोक्तनियमानुसारेण यद्यपि पाठक्रमे आदेशः प्रत्यासन्नः तथापि अर्थक्रमे स्थानी एव प्रत्यासन्नः अतिसन्निकृष्टः वर्तते। अतः स्थानीरूपो एव अलग्राह्यः। यतः अग्निहोत्रं ज्योति यवागुं पचति इत्यत्र प्रथमं यवागुं पचति तत्पश्चात् अग्निहोत्रं जुहोति इति धिया प्रकृतस्थलेपि स्थानिवत् इति एव प्रत्यासन्नः वर्तते। अतः स्थानिनः एव अलग्राह्यः। एवञ्च स्थानी इत्यस्य अलित्यनेन साकं कर्मधारय समासद्वारा अभेद संबंधेन अन्वयः भवति। तथा च सूत्रस्य अर्थः भवति निषेधवाक्यस्य अर्थः भवति स्थाने भूतो योवल तद्वृत्ति यो धर्मा तद्धर्मावच्छिन्न उद्देशताके विधौ आदेशो नास्थानि इत्यर्थो लभ्यते। अत्र समासे मानं वर्तते हो भगो अभो अपूर्वस्य योषि इति सूत्रे अशिग्रहण प्रयोजनस्य भाष्यं वर्तते। तर्हि भाष्ये इदानीं न गच्छामि। तर्हि किं भवति? यदि स्थाने भूतो युवल तद्वृत्ति यो धर्मा तद्धर्मावच्छिन्न उद्देशताके विधौ आदेशो नास्थानिवत् एवं भूतो अर्थः क्रियते चेत् रामाय इत्यत्र दोषः भविष्यति। दीर्घानापत्ति दोषः रामाय इत्यत्र भविष्यति। कथं? राम शब्दात् चतुर्थैकवचने
अनुबंध विनिर्मुक्त पदार्थ उपस्थितेः सत्वात् राम ए गिरिया अनेन सूत्रेण यकारे जाते अत्र यकारे सुत्वाभावात् सुपिचा अनेन सूत्रेण दीर्घा न भविष्यति। कथम स्थानीय एकारा स्थानीभूतो यो अल एकारा तदवृत्तियो धर्मः सुप्तधर्मः तद्धर्मावच्छिन्नोद्देश्यता विधि सुपिचा अनेन दीर्घिः तस्मिन् कर्तव्ये आदिषु न स्थानीय तथा तत्र स्थानीयमद्भावो न भविष्यति तर्हि रामा इत्यत्र दीर्घः न भविष्यति। अतः एतत् परिष्कारे दोषः। तर्हि रामाय अस्य प्रयोगस्य दीर्घा न पति दोषस्य वारणं कथम् इति जिज्ञासायाम् उच्यते। स्थानितायाम् अल्पव्याप्तधर्मावच्छिन्नत्वस्य निवेशः क्रियते। यतो हि तत्र मानं वर्तते कष्टाय कर्मणे इति सूत्रनिर्देशात्। तथा च लक्षणस्य स्वरूपं भवति अल्पव्याप्तधर्मावच्छिन्न स्थानिता समानाधिकरणीभूतो यो धर्मः तद्धर्मावच्छिन्नोद्देश्यता के विधौ आदेशो न स्थानिवत्। एतादृश परिष्कारे स्वीकारे रामाय इत्यत्र दोषः नास्ति। यतो हि तत्र स्थानीय एकारा क्षम्यताम् अल्पव्याप्तधर्मावच्छिन्न स्थानीयता समानाधिकरणीभूतो धर्मः सुप्तधर्मः नास्ति। कथं तत्र षष्ठी प्रकृत्यर्थतावच्छेदकमेव स्थानिता गृह्यते इति नियमात् अस्मिन् सूत्रे अत्र स्थानिता ज्ञत्वावच्छिन्ना वर्तते ज्ञत्वावच्छिन्ना नास्ति। अतः ज्ञत्वं च न अल्पव्याप्तधर्मः। यतो हि षष्ठी प्रकृत्यर्थतावच्छेदकमेव स्थानिता गृह्यते। यतो हि यथा षष्ठी गेरिया इत्यत्र ज्ञे इति षष्ठी प्रकृत्यर्थतावच्छेदकं ज्ञत्वम्। अतः अत्र स्थानिता ज्ञत्वावच्छिन्ना वर्तते न तु एत्वावच्छिन्ना वर्तते। एत्वं च न अल्पव्याप्तधर्मम् अर्थात् समुदायवृत्तिधर्मः वर्तते। तथा च अनलविधौ इति निषेधस्य प्रवृत्तिर्न भवति। अतः अल्पव्याप्तधर्मावच्छिन्न समानाधिकरणीभूतो धर्मः सुप्तधर्मः नास्ति। तथा अनलविधौ इत्यस्य अप्रवृत्त्या निषेधवाक्यस्य प्रवृत्त्या विधिवाक्यस्य प्रवृत्त्या रामा इत्यत्र दीर्घः भविष्यति नास्तिच्छति। परन्तु यदि अल्पव्याप्तधर्मावच्छिन्न स्थानिता समानाधिकरणीभूतो यो धर्मः तद्धर्मावच्छिन्न उद्देश्यता के विधौ आदेशो न स्थानीयः एतादृश लक्षणं क्रियते अर्थः क्रियते चेत् तर्हि वाक्यसंस्कारपक्षे रामायात्र इत्यत्र दोषः वर्तते। यतो हि वाक्यघटकपदानां यौक्पद्येन संस्काराः विवक्षितस्तदा राम ए अत्र इत्यवस्थायाम् एकारे एचो यवा यावा अनेन सूत्रेण अयादेशः प्राप्ता एवं च गिरिया अनेन सूत्रेण यादेशः प्राप्ता। अतः एकारे स्थानिता द्वयी प्रसक्ता विद्यते। तर्हि स्थानिता एका निष्ठापि जाता तथा सति अल्पव्याप्तधर्मः स्तुधर्मः अल्पव्याप्तधर्मावच्छिन्न स्थानिता समानाधिकरणी क्या अल्पव्याप्तधर्मावच्छिन्न स्थानिता समानाधिकरणीभूतो धर्मः सुप्तधर्मः जाता। तथा सति तद्धर्मावच्छिन्नोद्देश्यता विधि सुखिचा अनेन दीर्घ विधि। अतः रामाया तद्धर्मावच्छिन्नोद्देश्यता तस्मिन् कर्तव्ये सुखिचा इति सूत्र कर्तव्ये स्थानीयमद्भावो न भविष्यति। तर्हि वाक्यसंस्कारपक्षे दोषः तदवस्थः। अतः अस्य दोषस्य वारणं कथम् इति जिज्ञासा। तर्हि अस्य दोषस्य वारणं कथं भवति इति जिज्ञासायाम् उच्यते। तत्र लक्षणस्य परिष्कारः क्रियते। तर्हि लक्षणस्य परिष्कारः भवति अल्पव्याप्तधर्मावच्छिन्न स्थानिता निरूपिता आदेशताश्रय धर्मिकारूप प्रकारे भूतो यो धर्मः तद्धर्मावच्छिन्न उद्देश्यता के विधौ आदेशो न स्थानिवत्।
एतादृश परिष्कारे स्वीकारे रामायाति इत्यत्र दोषः नास्ति। कथं या निष्ठा आदेशिता निरूपिता एकानिष्ठा स्थानिता अस्ति, सा स्थानिता नहीं अल्पव्याप्य धर्मावच्छिन्ना अपितु ज्ञत्वावच्छिन्ना वर्तते। तथा सति अल्पव्याप्य धर्मावच्छिन्न समाना अल्पव्याप्य धर्मावच्छिन्न स्थानिता निरूपिता आदेशाश्रय आदेशता अस्ति अयादेशनिष्ठा तदाश्रय अयादेशा तद्धर्मावच्छिन्नोद्देशता का विधि अस्ति एव न। ततः अनलविधौ इत्यस्य अप्रवृत्त्या स्थाने विधिवाक्यस्य प्रवृत्त्या रामायाति इत्यत्र दोषः नास्ति। अतः लक्षणं भवति अल्पव्याप्य धर्मावच्छिन्न स्थानिता निरूपिता आदेशताश्रय धर्मिकारो प्रकारे भूतो धर्मावच्छिन्न उद्देशता के विधौ आदेशो न स्थानिवत् इत्यर्थे स्वीकार्य वाक्य संस्कार पक्षेपि दोषः नास्ति। तथा सति यदि एतादृश लक्षण स्वीक्रियते तथापि दोषः वर्तते। यतोहि अत्रार्थे बहवः दोषाः सन्ति। यतोहि प्रथमो दोषः अस्ति हलङ्ग्याभ्यो दीर्घः इति सूत्रविरोधः। द्वितीय दोषः ज्ञापकरणे दीर्घः इति वार्तिकविरोधः। एवञ्च अन्ये दोषाः सन्ति, बहवः दोषाः सन्ति। तर्हि सूत्रविरोधः कथं तर्हि उच्यते? किं भवति? सूत्रकारः हलङ्ग्याभ्यो दीर्घः श्रुतिस्य पृक्तं हल इत्यस्मिन् सूत्रे दीर्घकरणं किमर्थं करोति? तर्हि सिद्धान्तकौमुद्यां मूले एव दीक्षितेन निगदितं दीर्घः किम् अतिखट्वा निष्कौशाम्भिः। तर्हि खट्वाम् अतिक्रान्ता इति विग्रहे अत्यादया क्रान्ताद्यर्थे द्वितीयया अनेन वार्तिकेन समासे जाते एवञ्च एक विभक्ति च पुनर्निपाते अनेन सूत्रेण उपसर्गसंज्ञा जाते गोस्त्रियो उपसर्जनस्य अनेन सूत्रेण हर्स्त्वे च जाते अचः हर्स्त्वे जाते। तर्हि अतिखट्व तथा सति सुपीकृते अतिखट्वस्तु इत्यवस्थायाम् अत्र विधिवाक्येन स्थानिवद्भावं कृत्वा आप्तं च आरोप्य अत्र हलङ्ग्याभ्यो दीर्घः अनेन सूत्रेण श्लोको न स्यात्। अत एव सूत्रदीर्घः ग्रहणं कृतम्। परन्तु यदि अनलविधौ अस्य सूत्रस्य अर्थः क्रियते अल्पव्याप्य धर्मावच्छिन्न स्थानिता निरूपिता आदेशताश्रय धर्मिकारो प्रकारीभूतो यो धर्म तद्धर्मावच्छिन्न उद्देशता के विधौ आदेशो न स्थानीय इत्यर्थे स्वीकारे अत्र स्थानीयवद्भावो एव न भविष्यति। अतः सूत्रे यद् दीर्घकरणं कृतं तद् व्यर्थं भविष्यति। कथं इति चेत् प्रतिपाद्यते अत्र अल्पव्याप्य धर्मः अस्तु धर्मः अल्पव्याप्य धर्मावच्छिन्न स्थानिता आकारनिष्ठ स्थानिता स्थानिता निरूपिता आदेशता हर्षनिष्ठा आदेशता तद्धर्मिका रूपः अयं हर्ष अकारः आप्तवान् भवतु तत्र प्रकारीभूतो धर्मः आप्तो धर्मः तद्धर्मावच्छिन्न उद्देशता विधि लोक विधि तस्मिन् कर्तव्ये आदेशो न स्थानीवत्। अतः स्थानीवद् भावो न भविष्यति। अतः सूत्रकारेण यद् दीर्घग्रहणं कृतं तद् व्यर्थम्। एवञ्च ज्ञापग्रहणे दीर्घः इति वार्तिकविरोधोऽपि वर्तते। कथं ज्ञापग्रहणे दीर्घः? अस्य वार्तिकस्य तात्पर्यं वर्तते ज्ञाप गृह्यते यस्मिन् सूत्रे तत् ज्ञापग्रहणं सूत्रम् तस्मिन् सूत्रे दीर्घे भिन्ने कार्ये कर्तव्ये स्थानीयवद्भावो न भवति। तर्हि ज्ञापग्रहणं शास्त्रम् अस्ति हलङ्क्याभ्यो दीर्घः इति शास्त्रं तत्र दीर्घभिन्नकार्यम् अस्ति गोस्त्रियो अनेन सूत्रेण हर्षकार्यं दीर्घभिन्नं कार्यं वर्तते। अतः तत्र स्थानीयवद्भावो न भविष्यति इति अस्य वार्तिकस्य तात्पर्यं वर्तते। परन्तु
अनलविधौ अस्य सूत्रस्य एतादृशः अर्थः स्वीक्रियते तर्हि तत्र स्थानीयवद्भावः स्वयमेव प्राप्तं न भविष्यति, श्लोकस्य प्राप्तिरेव न भविष्यति। अतः वार्तिकविरोधः। एवञ्च हल्ङ्गाप्युदीर्घः सूत्रप्रयुक्तं हल् इति सूत्रे दीर्घग्रहणकृत प्रत्याख्यानपरभाष्यविरोधोऽपि वर्तते। यतोहि दीर्घग्रहणस्य भाष्यकारेण प्रत्याख्यानं कृतं। कथं? हलन्याभ्यो दीर्घः सूत्रस्य प्रयुक्तं हल् इत्यस्मिन् सूत्रे गीत्यत्र भाष्यकारेण ईकारस्य प्रशेषः कृता एवञ्च आप इत्यत्र आकारस्य प्रश्लेषं कृत्वा दीर्घग्रहणस्य प्रत्याख्यानं कृतं। यतोहि तत्र ईकारस्य प्रश्लेषे कृते एवञ्च आकारस्य प्रश्लेषे कृते सूत्रस्य अर्थः विहितः। गी रूपयः ईकारः, आप रूपो यः आकारः, तदुत्तर यः सूत्रस्य लोपः भवति। परन्तु एतादृशः अर्थः क्रियते चेत् तर्हि स्थानीयवद्भावो न भविष्यति। यथा दीर्घग्रहणकृत प्रत्याख्यान पर भाष्यविरोधोऽपि वर्तते। एवञ्च कृन्मे जन्ता इति सूत्रस्थ भाष्यविरोधोऽपि वर्तते। कथं? तत्र आधये इति अस्मिन् प्रयोगे किं भवति? आङ् उपसर्गपूर्वक धाय धारण पोषणयोः धातोः उपसर्गे घोः की अनेन सूत्रेण की प्रत्यय भवति। तथा सति आ धा अनुबन्धे जाते ई अत्र आतो लोप इति च अनेन सूत्रेण आकारस्य लोपे कृते आधि इति प्रयोगो भवति। तर्हि आधि अस्य चतुर्थैकवचने आधीने इत्यवस्थायाम् अत्र घेर्गिति अनेन सूत्रेण अलोन्त्य परिभाषाया अन्त्यस्य अला स्थाने गुणे कृते सति आधे अस्मिन् प्रयोगे किं भवति? अत्र विधिवाक्येन सूत्रस्य या विधिवाक्यं वर्तते तेन विधिवाक्येन ईकारे कृत्वं विद्यते। आदि इत्यत्र यः ईकारः वर्तते तत्र कृत्वं विद्यते, तत् कृत्वम् एकारे आरोप्यते। तर्हि एकारे यदा कृत्वम् आगच्छेत् तर्हि कृन्मे जन्ता अनेन सूत्रेण अव्यय संज्ञा भवति। अंगे अव्यय संज्ञा जाते अव्ययादात् सुपा अनेन सूत्रेण यः तत्र विभक्ति वर्तते ज्ञे तस्य लुक् प्राप्तो भविष्यति। तदवारणाय एकं वार्तिकं भाष्यकारेण एकं वार्तिकम् अस्ति अनिकारो कारो प्रकृति वा यस्य विधेः प्रकृति हर्षोकारा यस्य विधेः प्रकृति हर्षोकारा तर्हि तस्मिन् कर्तव्ये स्थानीयवद्भावो न भवति, स्थानीयवद्भावो न भवति। अस्य वार्तिकस्य भाष्यकारेण सन्निपात परिभाषया खण्डनं कृतं। कथं? यतोहि के सन्निपात विधिर्लक्षण सन्निपात निमित्तं विधिर्लक्षणो तद्विघा तस्य एतद् परिभाषया यया अस्या परिभाषया तर्हि किं भवति? घेत्वम् आदाय एव घेर्गिति अनेन सूत्रेण इकारस्य स्थाने गुणो भवति। तर्हि तदा सा एव एकारः एकारलोपे तस्य घातुको न भवति। अतः एवं प्रकारेण तत्र भाष्यकारेण सन्निपात परिभाषाया अनिकारोकारो प्रकृतिरिति वा अस्य वार्तिकस्य खण्डनं विहितं। परन्तु यदि एतादृश अर्थः स्वीक्रियते तर्हि कृन्मे जन्ता इति सूत्रविरोधः इति सूत्रस्थ भाष्यविरोधः एवञ्च ग्रहो लिटि दीर्घः इति सूत्रस्थ भाष्यविरोधोऽपि वर्तते। कथम्? अग्रहीत अस्मिन् प्रयोगे ग्रह उपादाने धातोः लुङ्लकारे चिलि तस्य स्थाने सिच् कृते सति अग्रह स त इत्यवस्थायां तत्र किं भवति? ग्रहो लिटि दीर्घः अस्ति सिचो प्रकृते अनेन सूत्रेण ईटागमे कृते एवञ्च ग्रहो लिटि दीर्घः अनेन सूत्रेण अपि किं भवति? इडागमस्य दीर्घः भवति। तर्हि
तत्र अवस्था भवति अग्रह ईस ईत प्रथम आर्धवस्तुकस्य डबलादेः अनेन सूत्रेण इडागमे जाते तत्र अस्ति शिशो प्रकृते अनेन सूत्रेण ईटागमे जाते तर्हि अवस्था भवति अग्रह ईस ईत इत्यवस्थायां किं करणीयं तत्र विधिवाक्येन यः एवञ्च तत्र यः इडागमो भवति तस्य ग्रहो लिटि दीर्घः अनेन सूत्रेण दीर्घः भविष्यति तर्हि अग्रह ईसा ईत इत्यवस्थायां दीर्घ इकारे इट्त्वम् आरोप्यते कथं विधिवाक्यस्य अर्थः अस्ति आदेशः स्थानिवृत्तिधर्मान् भवति तत्र आदेशः अस्ति दीर्घ इकार रूपादेशः आदेशः स्थानिवृत्तिधर्मान् भवति स्थानिवर्ते हर्ष इकार स्थानिवृत्तिधर्मः तत्र इट् धर्मः वर्तते तद्धर्मान् दीर्घ इकारोप भवति एवं प्रकारेण तत्र इट्त्वम् आदाय इट् इति अनेन सूत्रेण असलोपो भवति एवं एतद् भाष्यमस्ति परन्तु यदि अनलविधौ इत्यस्य अर्थः क्रियते अल्तोप्याप् धर्मावच्छिन्न स्थानिता निरूपिता आदेशाश्रय धर्मिकारोप प्रकारे भूतो यो धर्मः तद्धर्मावच्छिन्न उद्देश्यता के विधौ आदेशो न स्थाने इत्यर्थे इकारे सूत्र विरोधः विद्यते यतोहि तत्र अल्तोव्याप्यधर्मः तत्र अल्तोधर्मः एव वर्तते यतोहि स्वस्यापि स्वाव्याप्यम् भवितुम् अर्हति इति धिया तत्र अल्तोव्याप्यधर्मः अल्तोधर्मः अल्तोव्याप्यधर्मावच्छिन्नस्थानिता इकारनिष्ठस्थानिता स्थानिता निरूपिता आदेशता दीर्घ इकारनिष्ठा आदेशता तद्धर्मिकारोपः अयं दीर्घ इकारः इट्त्वान् भवति तत्र प्रकारे भूतो धर्म इट्तु धर्म तद्धर्मावच्छिन्न उद्देश्यता की विधि सलोप विधि तस्मिन् कर्तव्ये इति अनेन सूत्रेण सलोप विधि तस्मिन् कर्तव्ये आदेशो न स्थानेवत् अतः स्थानेवत् भावो न भविष्यति अतः ग्रहो लिटि दीर्घ इति सूत्रस्थ भाष्य विरोधः अपि वर्तते एतेषां दोषानां वारणं कथं भवति इति चेत् उच्यते इदानीं किं क्रियते उद्देश्यतायां साक्षात् इत्यस्य निवेशः क्रियते तर्हि लक्षणं भवति अल्तोव्याप्यधर्मावच्छिन्नस्थानिता निरूपिता आदेशताश्रय धर्मिका रूप प्रकारीभूत धर्मेण साक्षादवच्छिन्ना या उद्देश्यता तदुद्देश्यता के कार्य कर्तव्ये आदेशो न स्थानिवत् इत्यर्थेषु इकारे कुत्रापि दोषः नास्ति कथम् इति चेत् उच्यते प्रथमं सूत्रविरोधः उद्भाविता आसीत् तर्हि सूत्रविरोधः इदानीं नास्ति कथम् अल्तोव्याप्यधर्मः अस्तु धर्मः अतिखट्टः इत्यत्र इदानीं वदामि अल्तोव्याप्यधर्मः अस्तु धर्मः अल्तोव्याप्यधर्मावच्छिन्नस्थानिता आकारनिष्ठस्थानिता स्थानिता निरूपिता आदेशता हर्षनिष्ठा आदेशता तद्धर्मिकारोपः अयं हर्षकारः आप्तवान् भवतु तत्र प्रकारे भूतो धर्मः सुप्तधर्मः तेन धर्मेण साक्षादवच्छिन्ना उद्देश्यता नास्ति कथं हलङ्याभ्यो दीर्घा सतिस्सपृक्तं हल् अनेन सूत्रेण तदन्त तदादित्वावच्छिन्ना साक्षादुद्देश्यता वर्तते न तु आप्तावच्छिन्ना अतः अत्र साक्षादुद्देश्यता नास्ति तथा अनलविधौ इति सूत्रस्य प्रवृत्तिरेव न भविष्यति अतः स्थानीयवद्भावो भविष्यति नास्ति सूत्रविरोधः एवञ्च इदानीं कृन्मेजन्ता इत्यत्रापि सङ्घटनं क्रियते तत्रापि अल्तोव्याप्यधर्मः अल्तोव्याप्यधर्मावच्छिन्नस्थानिता इकारनिष्ठस्थानिता स्थानिता निरूपिता आदेशता एकारनिष्ठ आदेशता तदाश्रय एकारः तद्धर्मिकारोपः अयम् एकारः कृत्वान् भवति तत्र प्रकारीभूतो धर्मः कृतधर्मः तेन धर्मेण साक्षादवच्छिन्ना उद्देश्यता कृन्मेजन्ता अस्य सूत्रस्य न वर्तते यतोहि कृन्मेजन्ता अनेन सूत्रेण तत्र साक्षादवच्छिन्ना उद्देश्यता एजन्तत्वावच्छिन्ना वर्तते न तु कृत्वावच्छिन्ना तत्र तु परम्परया वर्तते अतः तत्रापि अनलविधौ इति निषेधः न प्रवर्तते अतः तत्र स्थानीयवद्भावो भविष्यति
अतः तत्र यः सूत्रस्थ विरोधः वर्तते कृन्मे जनता तदिदानीं नास्ति। एवञ्च ग्रहोलिटि दीर्घ इति सूत्रस्थ भाष्यविरोधोऽपि न वर्तते। कथं तत्र अल्तोव्याप्यधर्मः अस्तु धर्मः अल्तोव्याप्यधर्मावच्छिन्न स्थानिता इकारनिष्ठ स्थानिता स्थानिता निरूपिता आदेशता इकारनिष्ठ आदेशता तदाश्रय ईकारः तद्धर्मिका रूप अयम् ईकारः इट्तु वा न भवतु तत्र प्रकारीभूतो धर्म इट्तु धर्म तेन धर्मेण साक्षादवच्छिन्ना उद्देश्यता इति अस्य सूत्रस्य नास्ति इत्त्वावच्छिन्ना नास्ति अपितु तत्र सलोपत्वावच्छिन्ना वर्तते। तर्हि तत्रापि अनल्विधो अस्य प्रवृत्तिर्न भविष्यति। अतः तत्रापि स्थानीयवद्भावो भविष्यति। अतः तत्रापि सूत्रवस्तु भाष्यविरोधो नास्ति। अतः एतदेव लक्षणं समीचीनं। परन्तु यदि एतादृशलक्षणं स्वीक्रियते तथापि इदानीं एका जिज्ञासा भवति किं तत्र स्थानितायाम् अल्तोव्याप्यधर्मावच्छिन्नत्वस्य निवेशकरणस्य आवश्यकता नास्ति। यदि एतादृशः अर्थः स्वीक्रियते यतोहि तत्र रामाय इति प्रयोगसिद्ध्यर्थम् एव स्थानितायाम् अल्तोव्याप्यधर्मावच्छिन्नत्वस्य निवेशः कृतः। परन्तु इदानीं यदि एतादृशः परिष्कारः क्रियते स्थानिता निरूपितादेशता धर्मिकारूप प्रकारे बहुधर्मिण साक्षादवच्छिन्ना या उद्देश्यता तदुद्देश्यता की कार्य कर्तव्ये आदिषु न स्थानिवत् एतादृश परिष्कारे रामेत्यर्थदोषः अस्ति एव न। तर्हि तत्र अल्तोव्याप्तधर्मावच्छिन्नत्वस्य निवेशकरणस्य आवश्यकता एव नास्ति। कथं राम या इत्यत्र स्थानिता एकानिष्ठा स्थानिता निरूपिता आदेशता यकारनिष्ठा आदेशता तद्धर्मिकारोपः अयं यकारः सुप्तवान् भवतु तत्र प्रकारीभूतो धर्मः सुप्तधर्मः तेन धर्मेण साक्षादवच्छिन्ना उद्देश्यता सुप्त्या सूत्रस्य नास्ति। यतोहि सुप्त्या अनेन सूत्रेण अदन्तं गत्वावच्छिन्ना वर्तते अस्त्वावच्छिन्ना वर्तते सुप्तावच्छिन्ना तु परम्परया वर्तते। अतः तत्र अनलविधौ इति निषेधः प्रवर्तते एव न। अतः यद् स्थानितायाम् अल्तोव्याप्तधर्मावच्छिन्नत्वस्य निवेशं कृतं तन्न समीचीनं। तर्हि एतत् न वक्तुं शक्यते। कथं यतोहि अल्तोव्याप्तधर्मावच्छिन्नत्वस्य आवश्यकता विद्यते। कुत्र विद्यते रमायाम् इत्यस्मिन् प्रयोगे किं भवति रमाशब्दात् सप्तम्यैकवचने की विभक्तौ तत्र किं भवति अनुबंध विनिर्मुक्त पदार्थोपस्थितिः सत्वा रमा इत्यवस्थायां किं भवति तत्र आम भवति कि इत्यस्य स्थाने आम भवति केरां नद्यां गिव्या अनेन सूत्रेण। तर्हि रमा आम अत्र याडागमः क्रियते याडाप अनेन सूत्रेण। तर्हि किं भवति अत्र स्थानिता इकारनिष्ठ स्थानिता निरूपिता आदेशता आमनिष्ठा आदेशता तद्धर्मिकारूपा अयम् आम गिदवचनत्वान् भवतु तत्र प्रकारे भूतो धर्मः गिदवचनत्व धर्मः तेन धर्मेण साक्षादवच्छिन्ना उद्देश्यता याडापः अस्य सूत्रस्य विद्यते। तथा सति तस्मिन् कर्तव्ये आदेशो न स्थानीयवत्। अतः स्थानीयवद्भावो न भविष्यति। तर्हि रमायाम् इत्यत्र याडागमो न भविष्यति। अतः अत्र दोषः वर्तते। एतद् दोषवारणाय एव स्थानितायाम् अल्तोव्याप्तधर्मावच्छिन्नत्वस्य निवेशः अवश्यमेव करणीयं। कृते च अल्तोव्याप्तधर्मः अत्र न अस्ति अपितु अत्र अल्तोव्याप्तधर्मावच्छिन्नस्थानिता गित्वावच्छिन्ना वर्तते। अतः गित्वं च न अल्तोव्याप्तधर्मः अतः अनलविधौ इति निषेधः न प्रवर्तते। अतः रमायाम् अस्य प्रयोगस्य सिद्धिर्भविष्यति। अतः स्थानितायाम् अल्तोव्याप्तधर्मावच्छिन्नत्वस्य अवश्यमेव निवेशः करणीयम्।
तथा च लक्षणं भवति अल्तोप्याप्तधर्मावच्छिन्ने स्थानिता निरूपिता आदेशताश्रय धर्मिकारो प्रकारीभूतधर्मेण साक्षादवच्छिन्ना या उद्देश्यता तदुद्देश्यता के कार्य कर्तव्ये आदेशो नास्थानेवत्। परंतु पुनः अत्र जिज्ञास्यते यदि एतादृशः परिष्कारः स्वीक्रियते तथापि दोषः वर्तते कुत्र तर्हि दाम्नि अस्मिन् प्रयोगे कथं तर्हि उच्यते दामन शब्दात् अव्यक्तीकृते सति द्विवचने तर्हि दामन औ इत्यवस्थायां नपुंसकाच्च अनेन सूत्रेण औ स्थाने सी भवति तर्हि एवञ्च दामन इ अनुबन्धे लोपे कृते दामन इ इत्यवस्थायाम् अत्र विभाषागीष्यो अनेन सूत्रेण लोपे जाते दाम्नि अस्मिन् प्रयोगे एवञ्च इमौ इत्यवस्थायां दाम्नि इमे इत्यवस्थायाम् अत्र ईकारे द्विवचनत्वम् आरोप्यते विधिवाक्येन। तर्हि विधिवाक्यस्य अर्थः अस्ति आदेशः स्थाने वृत्तिधर्मान् भवति तर्हि आदेशः इकारादेशः स्थाने वृत्तिधर्मान् भवतु स्थानीय औकारा स्थाने वृत्तिधर्मः द्विवचनत्वधर्मः तद्वृत्तिधर्मान् आदेशः अपि भवति तर्हि इकारे द्विवचनम् आरोप्यते तर्हि किं भवति ईदुदे द्विवचनं प्रक्रियम् अनेन सूत्रेण किं भवति संज्ञां कृत्वा तत्र प्रकृति भावो भवति सन्धिकार्यं न भवति। परन्तु यदि अनलविधौ इत्यस्य एतादृशः अर्थः स्वीक्रियते चेत् तर्हि तत्र स्थानीयवद्भावे भावः एव न भविष्यति तर्हि तत्र दीर्घापत्तिदोषः वर्तते। कथम् अल्तोव्याप्यधर्मः अल्तोव्याप्यधर्मावच्छिन्नस्थानिता औकारिष्ठ स्थानिता निरूपिता आदेशा ईकारनिष्ठ आदेशता तद आश्रय एकारः तद्धर्मिकारोपा अयम् ईकारः द्विवचनत्वान् भवतु तत् प्रकारीभूतो धर्मः द्विवचनत्वधर्मः तेन धर्मेण साक्षादवच्छिन्नाद्देश्यता एतद् द्विवचनं प्रक्रियम् अस्य सूत्रस्य वर्तते। अतः अनलविधौ इति निषेधः प्रवर्तते स्थानीयवद्भावो न भविष्यति। तर्हि सुपि अनेन तत्र अकाशवर्णे दीर्घः अनेन सूत्रेण दीर्घः भविष्यति दाम्नि इमे इत्यस्मिन् प्रयोगे। अतः अस्य दोषस्य वारणं कथम् इति शङ्का। तर्हि अस्यां जिज्ञासायाम् उच्यते अत्र किं क्रियते स्थानितायां साक्षात् इत्यस्य निवेशः क्रियते तथा च लक्षणं भवति अल्तोव्याप्यधर्मेण साक्षात् वच्छिन्ना या स्थानिता तादेशस्थानिता निरूपिता आदेशताश्रय धर्मिकारूपकारीभूतधर्मेण साक्षादवच्छिन्ना या उद्देश्यता तदुद्देश्यता के कार्य कर्तव्ये आदेशो नास्थानेवत्। एतादृश परिष्कारः स्वीक्रियते तर्हि कुत्रापि दोषो नास्ति। कथम् इति चेत् उच्यते तर्हि किं भवति नपुंसकाच्च इत्यस्मिन् सूत्रे तस्मादित्यस्य इति सूत्रात् अव्यवहित इत्युक्ते इति पदं गच्छति एवञ्च परिति विशेष्यं भवति तर्हि सूत्रस्य नपुंसकाच्च अस्य सूत्रस्य अर्थः भवति क्लीवात् अङ्गात् औङ्गः परः शीर्ष्यात् इत्यर्थः लभ्यते। तर्हि यदि नपुंसकाच्च अस्य सूत्रस्य अर्थः क्रियते क्लीवात् अङ्गात् औङ्गः परः शीर्ष्यात् तर्हि तत्र अल्तोव्याप्यधर्मेण साक्षात् वच्छिन्ना उद्देश्यता नास्ति अपि तु अनपुंसकाच्च अस्य सूत्रस्य नास्ति अपि तु तत्र परत्वावच्छिन्ना साक्षात् उद्देश्यता स्थानिता वर्तते। तथा सति अनलविधौ इति निषेधः प्रवर्तते एव न यतो यत्तावच्छिन्ना साक्षात् स्थानिता न वर्तते अपि तु परत्वावच्छिन्ना वर्तते। अतः अनलविधौ इति निषेधः न प्रवर्तते तर्हि स्थानीयविधभावो भविष्यति द्विवचनत्वम् आगच्छति तर्हि दाम्नि इमे इत्यत्र प्रक्रियसंज्ञा भविष्यति एवञ्च तत्र सन्धि इत्यादिकं कार्यं न भविष्यति। अतः नास्ति दोषः। तथा च सूत्रस्य अर्थः भवति
अल्तोप्राप्य धर्मेण साक्षादवच्छिन्ना या स्थानिता तादि स्थानिता निरूपिता आदि स्वाश्रय धर्मिकारूप प्रकारे भूतो यो धर्म प्रकारे भूत धर्मेण साक्षादवच्छिन्ना या उद्देश्यता तदुद्देश्यता के कार्य कर्तव्य आदेशु न स्थानिवत् इत्यर्थे स्वीकारे कुत्रापि दोषः नास्ति इति नतं मतं वर्तते। एवं लक्षण एतादृशः अर्थः स्वीकार्येऽपि प्राचीनमते दोषो वर्तते प्रपठ्ये इत्यतः। अतः तस्य दोषस्य वारणं कथं भवति इति अहं यदा अग्रे वदिष्यामि या वीडियो माध्यमेन अग्रे प्रेषयिष्यामि इति उक्त्वा विरमामि। सर्वेभ्यो नमो नमः।